उद्वेति सुभग इत्यस्य सूत्रस्य मैत्रावरुणिर्वसिष्ठषिः सूर्यो देवता त्रिष्टुच्छन्दः जपे विनियोगः ओ उद्वे एति सुभगो विश्वचक्षाः साधारणः सूर्यो मानुषाणाम् चक्षु वरुणस्य देवश्चर्मे वयः द्वे एति प्रसवेता जना आनाम् महाङ्गेतुर्णवः सूर्यस्य समानञ्चक्रम् पर्याविवृत्सन्नयदे एतशो धूर्षु युक्तः विभ्राजामान उषसा आमुपस्था आद्रेवैरुदे एष मे एदेवः साविता चच्छन्दयः न प्रामिनाति धामा देवो रुक्म ओरुचक्षा उदे एति दूरे अर्थस्तरनिर्भ्रामानः नो नञ्जनाः सूर्ये एण अयन्नर्था आ उदुत्यरित्यस्य सोऽद्धस्य मयित्रावरुणिर्वसिष्ठषिः सूर्यो देवता प्रकाश्छन्दः अनन्त्यापुरवुष्णिकजपे विनियोगः ओ उदुत्यदर्शतम् वपुर्द्विवये एति प्रतिह्वरे यदे माशुर्वहाति शुर्वहाति देव एताशो विश्वस्मै चक्षासे अरम् शीर्ष्णः शीर्ष्णो जगातस्तस्थुषस्पतिम् समया विश्वमारजाः सप्त स्वसारस्वीताय सूर्यम् वह हरितो रथे तच्चक्षुर्देव हेतम् शुक्रमुच्चरात् पश्ये एम शरदः शतम् जीवे एम शरदः शतम् शान्ति शान्ति शान्तिः नमोऽस्तु सूर्याय सहस्ररश्मये सहस्र शाखान्वितसम्भवात्मने सहस्रयोगोद्भव नमः यल् मण्डलम् दीप्तिकरम् विशालम् रत्नप्रभम् देव्रमनादिरूपम् शङ्खम् चक्रायुधारिणम् श्रीनरसिंहम् महावीरम् नमामीर्णमुक्तश्चर्यमेतदभिवीक्षितु काम एषः राज्ञा सहैव निरगत् प्रथित प्रभावः क्षेत्रम् च

यन्मण्डलम् व्याधिविनाशलक्षम् यर्ग्यदुःसामसुसम्प्रगीतम् प्रकाशितम् येन च भूर्भुवस्वः पुनः तु माम् दत्सविदुर्वरेण्यम् यन्मण्डलम् वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगियोगजुषाम् च सङ्घाः पुना तु माम् तत्स विदुर्वरेण्यम् यन्मण्डलम् सर्वजनैश्च पूजितम् ज्योतिश्च कुर्यादिहमर्त्यलोके यत्काल कालाद्यमनादिरूपम् काला पुना तु माम् तत्स विदुर्वरेण्यम् यन्मण्डलम् विष्णुचतुर्मुखाख्यम् यदक्षरम् पापहरञ्जनानाम् यत्कालकल्पक्षयकारणम् च पुना